राष्ट्रपतिः द्रौपदी मुर्मुवर्यायाः पूर्वोत्तरयात्रायाः तृतीयो दिवसः। राष्ट्रपतिः अद्य असम प्रशासनस्य केन्द्रीय परिवहन राजमार्ग मन्त्रालयस्य पेट्रोलियम प्राकृतिक वात मन्त्रालयस्य रेल मन्त्रालयस्य च विभिन्नाः परियोजनाः उद्घाटयिष्यति। परियोजनासु सुविधायुतानि प्रतिरूपाणि सन्ति। रक्षा मंत्री राजनाथ सिंह राष्ट्रीय युद्ध स्मारक परिसरे मां भारती के सपूत इति अन्तर्जालफलकम् उद्घाटयिष्यति। अनेन नागरिकाः सशस्त्र सेना युद्ध हताहत कल्याण कोषाय अवदातुम् अर्हाः भविष्यन्ति। वीरगतिं प्राप्तानां सैनिकानां परिवारेभ्यः साहाय्यं भविष्यति। त्रिदिवसीया पंचमा दक्षिणैशिया जियो विज्ञान उपवेशनं जयपुरे अद्य प्रारप्स्यते। प्राकृतिकवाततैलानाम् उत्कृष्टोत्पादनस्य नवीनतम शोधविषयाः चर्चिष्यन्ते। प्रसिद्धाः विशेषज्ञाः विचारयिष्यन्ते। सप्तदशतमं प्रवासी भारतीय दिवस सम्मेलनम् इन्दौर नगरे आयोक्ष्यते। सम्मेलनेन अनेन सम्बद्धस्य अन्तर्जालीय फलकस्य प्रारम्भावसरे विदेशमन्त्री एस जयशंकरः अवोचत् विदेशेषु निवसद्भिः प्रायः 3 कोटि प्रवासी भारतीय समुदायैः सह सम्पर्कसाधनं प्रशासनस्य सर्वोच्च प्राथमिकता। आर्थिक पुनरुत्थानस्य पथि अग्रे वर्धयता भारतदेशेन वैश्विकमानकानि स्थापितानि। वित्तमन्त्रिणः निर्मला सीतारमणस्य वाशिंग्टन राजधान्यां जॉन्स हॉपकिन्स विश्वविद्यालये सम्बोधनम् अकथयत् वैश्विकदेशाः भारतस्य उपलब्धीन् स्वीकुर्वन्ति। भुवनेश्वरे क्रीड्यमानायां पादकन्दुक महिला विश्वचषक स्पर्धायाम् अद्य भारतस्य द्वन्द्वः मोरक्को दलेन सह। स्पर्धायां प्रथम विजयस्य उद्देश्येन सह मोरक्को विरुद्धे भारतीयं दलं क्रीडिष्यति। भारत श्रीलङ्कयोर्मध्ये एशिया चषक महिला क्रिकेट स्पर्धायाः अन्तिमो द्वन्द्वः क्रीडिष्यते। श्रीलङ्का दलेन पाकिस्तान दलम् 1 धावनाङ्केन पराजित्य अन्तिमे चक्रे स्थानं प्राप्तम्। अभिवादये, अहमस्मि प्रज्ञा, अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः पूर्वोत्तरस्य यात्रायाम् अस्ति। राष्ट्रपतिः अद्य असम प्रशासनस्य केन्द्रीय परिवहन राजमार्ग मन्त्रालयस्य अग्नितैल प्राकृतिक वात मन्त्रालयस्य रेल मन्त्रालयस्य च विभिन्नाः परियोजनाः उद्घाटयिष्यति। तासाम् आधारशिलामपि स्थापयिष्यति। परियोजनासु इमासु सुविधायुतानि आदर्श आंगनवाड़ी केन्द्राणि, मिशन सौभाग्यस्य शुभारम्भः, सिलचर नगरे भारतीय तैल निगमस्य अग्नितैल संग्रहागारेण सह राजमार्ग परियोजनानाम् उद्घाटनं सम्मिलितमस्ति। एतदतिरिच्य राष्ट्रपतिः असमस्य चाय वाटिका क्षेत्रेषु शतानाम् आदर्श माध्यमिक विद्यालयानां, गुवाहाटी राजधान्यां राजमार्ग परियोजनानाम् आधुनिक कार्गो प्रशिक्षण परिषदः अपि शिलान्यासं करिष्यति। गुवाहाटीतः लुमडिङ्गं प्रति, नागालैण्डस्य शोखुवी पर्यन्तं, मेघालयस्य मेन्दिपाथर पर्यन्तं च रेलयानं हरितपताकां दर्शयित्वा आरप्स्यते। रक्षामंत्री राजनाथ सिंह अद्य नवदिल्ल्यां राष्ट्रीय युद्ध स्मारक परिसरे आयोक्ष्यमाणे एकस्मिन् समारोहे सशस्त्र बल युद्ध हताहत कल्याण कोषाय मां भारती के सपूत इदम् अन्तर्जालीय फलकम् उद्घाटयिष्यति। सशस्त्र बल युद्ध हताहत कल्याण कोषः एकः त्रिसेवाकोषो वर्तते। अयं युद्धे मृतानां वीरभटानां परिजनेभ्यः आश्रितेभ्यश्च सत्वरं वित्तीयानुग्रह साहाय्यं प्रदातुम् उपयुज्यते। भारत प्रशासनेन कार्यक्षेत्रे सक्रिय सैन्य अभियानेषु मृतेभ्यः दिव्यांग भटेभ्यश्च महत्संख्यायां कल्याण योजनाः प्रारब्धाः।
नागरिकैः व्यवसायिप्रमुखैः उद्योगजगतः प्रमुखैश्च योद्धॄणां तेषां कुटुम्बस्य कल्याणाय अवदानं प्रदीयते। अस्मिन् कर्मणि भारतीयानां सहभागितायै अन्तर्जालीयफलकमिदम् आरप्स्यते। अभिनेता अमिताभ बच्चनः अस्य सद्भावना राजदूतः भविष्यति। समारोहे मुख्यरक्षासदस्यैः सेनाप्रमुखेण परमवीरचक्रपुरस्कारविजेतृभिः रक्षामन्त्रालयस्य अन्य प्रमुख अधिकारिभिः समं व्यवसायिप्रमुखाः नैके गणमान्यजनाश्च उपस्थिताः भविष्यन्ति। समारोहे युद्धेषु अलङ्कृतानां सैनिकानां पितरौ सम्बन्धिनश्च आमन्त्रिताः सन्ति। जयपुरे अद्यारभ्य त्रिदिवसीयस्य पञ्चमस्य दक्षिणैशिया जीवविज्ञानसम्मेलनस्य शुभारम्भो भविष्यति। प्राकृतिकवाततैलस्य उत्तमोत्पादने नवीनतम शोधाः प्रदातुं जियो इण्डिया इत्यस्य कार्यक्रमस्य आयोजनं क्रियते। केन्द्रीय अग्नितैल समवायानां प्राकृतिकवातनगरीय प्रकरणानां च मन्त्री हरदीप सिंह पुरी अस्य सम्मेलनम् उद्घाटयिष्यति। एसोसिएशन ऑफ पेट्रोलियम जियोलॉजिस्ट पक्षतः सम्मेलनस्य आयोजनं क्रियते। सम्मेलने भारत, संयुक्त राज्य अमेरिका, नॉर्वे, यूरोपीय संघादि समेत्य अन्य देशानां शताधिकैः विशेषज्ञैः चर्चयितुं भागं ग्रहीष्यन्ति। विगत 15 वर्षेषु अन्ताराष्ट्रिय सम्मेलनरूपेण जियो इण्डिया सम्मेलनस्य महत्त्वं वर्धितम्। जीवाश्मेन्धनं, डीकार्बनाइजेशन, प्रवर्तितोर्जादि सम्मेलनार्थं विषयरूपेण सन्ति। विदेश मंत्री डॉक्टर एस जयशंकरः, मध्यप्रदेशस्य मुख्यमंत्री शिवराज सिंह चौहानः इत्येताभ्याम् अग्रिम 17तम प्रवासी भारतीय दिवस सम्मेलनम् इत्यनेन सम्बद्धम् अन्तर्जालस्थानम् आरब्धम्। 17तमस्य प्रवासी भारतीय दिवस सम्मेलनस्य आयोजनं मध्यप्रदेश प्रशासनस्य सहयोगेन अग्रिमे वर्षे जनवरी मासे 8 दिनाङ्कतः 10 दिनाङ्कं यावत् इन्दौरनगरे आयोक्ष्यते। प्रधानमन्त्री नरेन्द्र मोदी प्रवासी भारतीय दिवस सम्मेलनस्य उद्घाटनं करिष्यन्ति। तत्रैव राष्ट्रपतिः द्रौपदी मुर्मुः सम्मेलनस्य समापनसत्रस्य आध्यक्ष्यं निर्वक्ष्यति। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः वाशिंग्टन इत्यस्यां राजधान्यां जॉन्स हॉपकिन्स विश्वविद्यालयस्य उन्नतान्तर्राष्ट्रीयाध्ययन केन्द्रे भारतस्य विलक्षणां डिजिटल पब्लिक गुड्स इति अवधारणां तस्यां बहुयामि प्रभावञ्च आलक्ष्य समबोधयत्। तया कथितं यत् प्रौद्योगिक्याः उपयोगेन भारतदेशे सुशासनं स्थाप्यते, येन परिवर्तनं परिलक्षितम्। वित्तमन्त्री अवोचत् भारते ग्रामस्तरपर्यन्तं good governance in India is being achieved, and I wouldn't say it's already completely achieved, it's being achieved by use of technology, and a certain transformation has happened, which I can say with certain confidence in the last 2 years. The level of acceptance, the level of adaptation by the people is unbelievable. ग्रामस्तर पर्यन्तं डिजिटल अवसंरचनायाः विस्तारम् अभवत्। सर्वान् विभ्रमान् निराकृत्य भारतस्य ग्रामजनैः सरलया डिजिटल संस्कृतिः अङ्गीकृता। गतवर्षद्वये जनानां स्वीकृतिः अनुकूलनस्य स्तरञ्च अविश्वसनीयमस्ति। Infrastructure being laid for digital technology to reach everywhere, and people being trained at the local level in the local language, and softwares being provided which can translate everything in the local language. The initial inhibition which people had were all removed. स्वीये सम्बोधने निर्मला सीतारमणेन भणितं यत् अद्य भारतदेशे आयकर व्यवस्था समग्रतया अङ्कीयपटले व्यवस्थितीकृता। Today everything that India collects is through the digital networking. There are no inspectors visiting your office to say you have to pay up this much as per this rate. Pay. No. You can make your claim, you pay your assessments, you actually fight with the income tax department saying you've taken too much from me, you better refund. All that happens on the digital platforms. Appeals are on digital. Settlements are on digital. भारते प्रतिग्रामं शिक्षायाः प्रकाशः प्रसारयितुं राष्ट्रिय प्रसारक दूरदर्शन माध्यमेन प्रायः 200 वाहिन्यः आरब्धः।
येन कठिनसमये अपि अस्माकं बालाः शिक्षावञ्चिताः न स्युः इति। 200 channels have been dedicated through the government's public television channel for schools to have by-class education in their mother tongue. And India obviously has more than 15 official recognized languages. So children can learn from watching the television in their house, and it's not a fancy charge-paid channel. It is Doordarshan, which is again a public good. You don't pay fees for it. So 200 channels have been dedicated so that education can be taken digitally to schools. प्रधानमन्त्री नरेन्द्र मोदी ऊना जनपदे नैकाः विकासपरियोजनाः समुद्घाटयत्। तेन ऊनातः दिल्लीप्रदेशाय वन्दे भारत रेलयानं प्रारब्धम्। इयं देशे चतुर्थी रेलयानसेवा अस्ति। पूर्वमपेक्षया इदं रेलयानस्य उन्नतं संस्करणं वर्तते। अनेन देशे पर्यटनं वर्धयितुं जनेभ्यः तीव्रगतिकां यात्रां प्रापयितुं च सौविध्यं भविष्यति। प्रधानमन्त्रिणा रेलयानस्य अभ्यन्तरं गत्वा अस्य निरीक्षणं कार्मिकैः सह संवादश्च विहितः। प्रधानमन्त्री ऊना जनपदस्य हरोली क्षेत्रे औषधोद्यानम् अस्थापयत्। ऊनविंशतिकोटिरूप्यकात्मकम् उद्यानमिदम्। उद्यानेन अनेन आयातनिर्भरतायां नैयून्यं सम्भाव्यते। प्रधानमन्त्रिणा मोदिना कथितं यत् सम्प्रति हिमाचलप्रदेशस्य विकासाय अभूतपूर्वकार्याणि प्रवर्तन्ते। प्रधानमन्त्री नरेन्द्र मोदी चम्बा क्षेत्रे द्वयोः जलीय विद्युत् परियोजनायाः आधारशिलां स्थापितवान्। एते परियोजने 48 मेगावाट् मितायाः छञ्जु तृतीया जलीय विद्युत् परियोजना अपि च 30 मेगावाट् मितायाः देवथल छज्जु जलीय विद्युत् परियोजना च स्तः। उभाभ्यां परियोजनाभ्यां प्रतिवर्षं 77,200 मिलियन यूनिट् मितं विद्युदुत्पादनं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी डबल इंजन इति राज्य केन्द्रयोः सर्वकारस्य वर्णनं कुर्वन् वदति यत् अनेन राज्ये विकासं द्विगुणितश्रमेण समम् अग्रे वर्धनस्य कार्यं कृतमस्ति। आज हिमाचल के पास डबल इंजन की सरकार की ताकत है। अब डबल इंजन की ताकत ने हिमाचल के विकास को डबल तेजी से आगे बढ़ाया है। पहले सरकारें सुविधाएं वहां देती थी जहां काम आसान होता था, जहां मेहनत कम लगती थी और राजनीतिक लाभ ज्यादा मिल जाता था। सड़क हो, बिजली हो, पानी हो, ऐसी हर सुविधा के लिए पहाड़ी क्षेत्रों, जनजातीय क्षेत्रों का नंबर सबसे अंत में आता था। लेकिन डबल इंजन की सरकार का काम, हमारा काम करने का तरीका ही अलग है। हमारी प्राथमिकताएं हैं लोगों के जीवन को आसान बनाना। कर्णाटक हिजाब प्रकरणे उच्चन्यायालयस्य निर्णयविरुद्धं प्राप्तयाचिकासु अधुना उच्चतमन्यायालयस्य पीठं वादश्रवणं करिष्यति। प्रकरणस्य वादश्रवणे न्यायाधीशः हेमन्तगुप्तः, न्यायाधीशः सुधांशु धूलिया इत्यनयोः मतवैभिन्यकारणात् प्रकरणमिदं कार्याचरणाय मुख्यन्यायाधीशाय प्रेषितम्। स्वीये निर्णये न्यायाधीशः हेमन्तगुप्ता राज्यप्रशासनादेशम् उचितमिति उक्तवान्। अनेन कर्णाटक उच्चन्यायालयस्य निर्णयविरुद्धं सर्वाः याचिकाः निरस्ताः। तत्रैव न्यायाधीशः सुधांशु धूलियाः उक्तवान् यत् विषयोऽयं नास्ति यत् हिजाब परिधानम् इस्लामस्य अभिन्नाङ्गम् अस्ति न वा। इदं तु वैयक्तिकाभिरुचेः विषयोऽस्ति। निर्णयलेखनसमये बालिकाशिक्षा एव मत्कृते मुख्यविषयो आसीत्। अवधेयास्पदं यत् कर्णाटक उच्च न्यायालयेन विद्यालयेषु कक्षाभ्यन्तरे हिजाबधारणस्य प्रतिबन्धस्य राज्यप्रशासनस्य एषः निर्णयः उचितः प्रतिपादितो आसीत्। अस्य आदेशस्य विरुद्धं कतिपयाभिः छात्राभिः अप्राशासनिकसंस्थाभिश्च उच्चतमन्यायालये याचिकाः प्रदत्ताः। क्रीडावार्तायाम् पादकन्दुक महिला विश्वचषक स्पर्धायाः शुक्रवासरे द्वितीये समूहद्वन्द्वे मोरक्को विरुद्धं भारतीयं दलम् उत्कृष्टप्रदर्शनाय प्रयतिष्यते। प्रथमे द्वन्द्वे 8 गोलकैः सह भारतीयं दलं पराजितम्। भारताय द्वन्द्वोऽयं न सरलः, यतोहि मोरक्को दलेन अफ्रीकी स्पर्धायाम् उत्कृष्टप्रदर्शनेन अस्यां स्पर्धायां स्थानं प्राप्तम्। अस्याः विश्वचषक स्पर्धायाः आतिथ्यत्वेन भारतं स्पर्धायां प्राविशत्।
भारतीय महिला क्रिकेट दलम् एशिया चषक स्पर्धायाः अन्तिमे चक्रे प्राविशत्। स्पर्धायाः प्रथमे उपान्तिमे चक्रे भारतीयदलेन थाईलैण्ड दलं 74 धावनाङ्कैः परास्तीकृतम्। भारतेन थाईलैण्डस्य सम्मुखम् 49-उत्तरैकशत धावनाङ्कानां लक्ष्यं स्थापितम्। प्रत्युत्तरे थाईलैण्ड दलेन 20 कन्दुकचक्रे नवस्तोभानां हानिपुरस्सरं 74 धावनाङ्काः अधिगतवताः। भारतीय दलस्य आद्य क्रीडिका शेफाली वर्मा सर्वाधिकान् 42 धावनाङ्कान् प्राप्तवती। तत्रैव दलनायिकया हरमनप्रीत कौरेण 37, जेमिमा रोड्रिगेजेन च 27 धावनाङ्कानाम् अवदानं दत्तम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।